अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाद्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनविदन्तमोयेनापास्तं स हि विजयते यामुनमुनिः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्दकल्याण निधये विष्णवे नमः। श्रीमद्वेदार्थसंग्रहे 32 वर्गः अनुवर्तनभागः। तत्र घटकश्रुत्यविरोधेन अभेदश्रुतीनाम् अर्थवर्णनघट्टः आलोक्यमानः आसीत् ह्यः। मध्ये अवरोधः अभवत्। तत्र नित्यो नित्यानां चेतनश्चेतनानां एको बहूनां यो विदधाति कामान् प्रधानक्षेत्रज्ञपतिर्गुणेशः ज्ञाज्ञौ द्वावजावीशनीशौ इत्यादि श्रुतिशतैः तदुपब्रह्मणैश्च उपब्रह्मणभूतेन रूपेण तु स्मृतयः भवन्ति, पुराणानि भवन्ति। तदपि एतदेव उपपादयन्ति। जगत्सर्वं शरीरन्ते यः पृथिव्यां तिष्ठन् यं पृथिवी न वेद यस्य पृथिवी शरीरम् इत्येवं रूपेण श्रुतिः यत् अगायत् तदेव अर्थतत्त्वं स्मृतिः पुराणानि च निखिलानि तदुपब्रह्मणभूतानि निखिलान्यपि उपपादयन्ति। हे एतत् सर्वं जगत् ते शरीरं तव शरीरम् इदं सम्पूर्णं जगत् अतः तव स्थिररूपेण स्थितिः एतस्मिन् वसुधातले एव भवति। अतः ते स्थैर्यं वसुधातलं तव स्थिररूपेण अवस्थानं यत्र क्वापि वर्तते चेत् तत् वसुधातले एव, पृथिवीतले एव, जगति एव, अन्यत्र कुत्रापि नास्ति। यतोहि अत्र त्वां भगवन्तं ईश्वरं परमपुरुषम् अधिष्ठातारं स्पष्टरूपेण अवगन्तुम् अवगत्य उपास्य च त्वां प्राप्तुं सन्नद्धाः सन्तः प्रवर्तमानाः भवन्ति। अतः स्थैर्यं च ते वसुधातलम्। न केवलं तावदेव यत्किञ्चित् सृज्यते येन सत्त्वजातेन वै द्विजा तस्य सृज्यस्य सम्भूतौ तत्सर्वं वै हरेस्तनुः। सत्त्वजातेन यत्किञ्चित् सृज्यते, सत्त्वादिगुणजातेन इत्यर्थः। गुणसमूहेन सत्त्वगुणपरिपूर्तिः अस्ति चेत् तदाधिक्यं वर्तते चेत् सात्विकस्यैव वस्तुनः सृष्टिः जगतीतले भवति। रजोगुण आधिक्यं चेत् राजसानां पदार्थानां वस्तूनां पुरुषाणां जनानां च सृष्टिर्भवति। तमोगुण आधिक्यं भवति चेत् तदानीं तामसिकानां च राक्षसप्रभृतीनां च अन्येषां तामसानां पदार्थानां च जगतीतले सृष्टिर्भवति। हे द्विजा इत्येवं रूपेण संबोध्य सत्त्वजातेन यत्किञ्चित् सृज्यते तत्सर्वमपि सृज्यस्य सम्भूतौ, सृज्यस्य अस्य सम्भवः उत्पत्तिः भवति खलु। तत्र सर्वत्रापि सह एव कारणकर्ता, स एव शरीरूपेण अवस्थितः,
स एव अंतर्यामिरूपेण नियामकरूपेण ईश्वररूपेण अवस्थितः। अतः सृज्यं सर्वमपि हरेः तस्य श्रीकृष्णस्य परमात्मनः तनुः शरीरं शरीरं वै शरीरमेव खलु इत्येवं रूपेण उपपादयति। सः स्वतः एव उपपादयति। अहमात्मा गुडाकेश सर्वभूताशयस्थितः। हे गुडाकेश, गुडाका नाम निद्रा, निद्रायाः ईशः। शिष्यः उपासकः परमपुरुषस्य उपासकः परमपुरुषस्य अनुसन्धाता मोक्षमार्गी यो वर्तते सः सर्वप्रथमं गुडाकायाः जयं प्राप्नुयात्, निद्रातः जयं प्राप्नुयात्। यो निद्राति अधिकादधिकं निद्राति तर्हि अधिकादधिकः अलसः। सः उपासनार्थं भगवदनुसन्धानार्थं भगवत्प्राप्त्यर्थं भगवत्कैङ्कर्याद्यर्थमपि सर्वथा अयोग्यः। एष तु अर्जुनः तस्य शिष्यः, सः सम्राट् गुडाकामपि जितवान् अतएव निद्रामपि जितवान् अतएव अहोरात्रमपि युद्धादिकं कर्तुं समर्थः। सर्वैरपि अस्माभिः मोक्षमार्गिभिः निखिलैः अपि उपासकैः निद्राजयः प्राप्तव्यः। तदानीमेव लोके साधयितुं शक्यते। धर्म अर्थ कामादि अर्थे एव कामादि संपादने एव निद्राजयः अपेक्षितः, तर्हि मोक्षविषये किमुत? अतः तं गुडाकेशम् अर्जुनं हे गुडाकेश इति सम्बोध्य केवलं निद्रायाः जयं प्राप्य उपासनं करोति चेत् न भवति। भूतेषु भूतेषु विचित्य धीराः प्रेत्यास्माल्लोकादमृता भवन्ति इत्युक्तरीत्या प्रत्येकस्मिन्नपि भूते पदार्थे भूतजाते एकैकस्मिन्नपि वस्तुनि अणु रेणु तृण काष्ठादिषु सर्वत्रापि अंतर्यामि रूपेण तस्य आशये अंतः सर्वरहस्य रूपेण यः स्थितः भूताशय स्थितः तस्य परिचयः प्राप्तव्यः, तस्य अनुसन्धानं कर्तव्यम्। नाम सर्वत्रापि सर्वेष्वपि वस्तुषु परमपुरुषस्य ईश्वरस्य अनुसन्धानं मनाक् कर्तव्यम्। यतः हे अर्जुन, अहं सर्वस्य हृदि इति चेत् केन्द्रस्थानं, यस्य यत् केन्द्रस्थानं वर्तते तत्र अहं सन्निविष्टः सम्यक् विशेषेण उपस्थितः अस्मि। अतः अहमेव तत्र उपस्थितः, मत्तः एव प्रत्येकस्य जीवस्य स्मृतिः ज्ञानं ज्ञानाभावः सर्वोऽपि। मत्तस्मृतिर्ज्ञानमपोहनञ्च, मत्परस्तादेव ज्ञानम्। एते ज्ञानिनः भवन्ति खलु, ते अहं तत्र आशये स्थितः हृदि संस्थितः अतः ते ज्ञानिनः। अहं तत्र आशये स्थितः अतः ते यत् ज्ञातं तत् समये स्मरन्ति। मत्तः एव स्मृतिः। यत्र क्वापि तेषां कृते ज्ञानस्य ऐश्वर्यस्य अन्यस्य स्मृतेः अभावोऽस्ति चेत् तदपि मत्तः एव। यतोहि अहं तत्र हृद्देशे अर्जुन तिष्ठति इत्युक्तरीत्या अहं तत्र स्थित्वा तस्य सम्पूर्णस्य सञ्चालनं करोमि, भ्रामयन् सर्वभूतानि। अतः मत्तः ज्ञानमपोहनञ्च
इत्यादि वेदविदग्रेसराः वेदे एव न वेदं सम्पूर्णरूपेण अधिगम्य ये परम् अग्रेसराः अभवन् विपश्चिदपश्चिमाः विद्वांसः अभवन् वेत्तारः अभवन् उपासकाः अभवन् तत्तादृशाः ऋषयः के वाल्मीकिपराशरद्वैपायनवचोभिश्च वाल्मीकिः श्रीमद्रामायणे वक्ति पराशरः तत् श्रीमन्महाभारते वक्ति द्वैपायनः सोऽपि अत्र पुराणेषु सर्वत्रापि उपपादयति अतः परस्य ब्रह्मणः सर्वस्य आत्मत्वावगमात् परब्रह्म इति चेत् सर्वस्यापि आत्मा आग्रव्याप्तौ सर्वत्रापि आप्नोति इति आत्मा सर्वं व्याप्य अवतिष्ठते सर्वत्रापि नियामकरूपेण अन्तर्यामिरूपेण विभुरूपेण व्याप्य विद्यमानः अतः चिदचिदात्मकम् इदं यत् जगत् वर्तते जगत् इति चेत् किमस्ति चित् अचित् चेतनः अचेतनः चेतनाचेतनप्रपञ्चः यो वर्तते सः तस्य आत्मनः परमपुरुषस्य परमात्मनः सर्वत्र व्याप्य विभुरूपेण विद्यमानस्य अन्तर्यामिणः तस्य पूर्णपुरुषोत्तमस्य शरीरमेव खलु अतः स्पष्टयति चिदचिदात्मकस्य वस्तुनः जगतः तच्छरीरत्वावगमात् तस्य शरीरं तच्छरीरं तस्य परमपुरुषस्य आत्मनः शरीरत्वावगमात् ज्ञायते शरीरं तु शरीरिणः प्रकारः एव यथा मम शरीरं मत्कृते प्रकारः विशेषणम् अतः अहम् एतस्मिन् जन्मनि एतद् शरीरे भवामि अन्यस्मिन् जन्मनि अन्यस्मिन् शरीरे भवामि शरीरम् इत्याकारकं तु प्रकारः एव एवं मयि अपि सः परमपुरुषः एव मुख्यरूपेण वर्तते अतः मम शरीरमपि तत्कृते एव प्रकारः अहम् आत्मा जीवः अपि तत्कृते एव प्रकारः अतः चिदचिदोः द्वयोः अपि तत्प्रकारत्वम् शरीरस्य च शरीरिणं प्रति प्रकारतयैव पदार्थत्वात् शरीरम् इत्याकारकं शरीरिणः प्रकारतया एव विशेषणतया एव पदार्थत्वं भवति नाम विशेषणरूपमेव तद्वस्तु सर्वथा विशेष्यं तु न भवितुमर्हति अतः शरीरशरीरिणोश्च धर्मभेदेपि शरीरस्य धर्मः अन्यः शरीरिणः धर्मः अन्यः यस्य चेतनस्य यत् सर्वात्मना शेषभूतं तत् शरीरं परमपुरुषरूप आत्मनः कृते इदं सर्वात्मना शेषभूतम् इदं पाञ्चभौतिकं शरीरं न केवलं पाञ्चभौतिकं शरीरम् अस्य पाञ्चभौतिकस्य शरीरस्य अन्तः विद्यमानः यः अहम् अस्मि जीवः सोऽपि तत्कृते एव शेषभूतः अतः शेषत्वम् अस्य स्वरूपं शेषित्वं तस्य स्वरूपम् अतः धर्मभेदेन शेषत्वशेषित्वरूपधर्मभेदेन तयोः द्वयोः अपि उभयोः शरीरशरीरिणोः भेदः अस्ति धर्मभेदेपि तयोः असङ्करात् साङ्कर्यं नास्ति कुतः सर्वशरीरं ब्रह्म चेतनाचेतनं निखिलमपि यस्य शरीरं तत् परं ब्रह्म यस्य शरीरं भवति चेतनाचेतनं निखिलमपि तस्य शरीरं भवति अतः चेतनाचेतनशरीरः परमपुरुषः परं ब्रह्म चेतनाचेतनशरीरं ब्रह्म चेतनम् अचेतनं च शरीरं यस्य तत् चेतनाचेतनशरीरं ब्रह्म अनेन ब्रह्मणः परमपुरुषस्य वैभवमेव प्रतिपादितं भवति सम्पूर्णं जगत् तस्य प्रकारः तस्य शरीरं तदधीनं
तद्भृत्यरूपेण विद्यमानं दासरूपेण विद्यमानम् इत्येवं रूपेण उच्यते चेत् तन्नियाम्यमेव इदं निखिलं जगत् इति कथनेन यः नियामकः सर्वशेषी ईश्वरः परमपुरुषः वर्तते तस्य वैभवं खलु प्रतिपादितं भवति। तादृश वैभव प्रतिपादिकाः इमाः श्रुतयः काः सामानाधिकरण्य श्रुतयः तत्त्वमसि अयमात्मा ब्रह्म अहं ब्रह्मास्मि इत्यादीनि यानि वाक्यानि वर्तन्ते तानि सर्वाण्यपि प्रकारेण सह सामानाधिकरण्यम् उपपादयति। यथा लोके विशेष्यः घटः विशेषणं नैल्यं तदानीं नीलो घटः इत्युच्यते। नीलो घटः इति कथनेन घटस्य वैभवः एव खलु नीलपदेन प्रतिपादितो भवति। समानाधिकरण्यमस्ति विभक्तिकत्वमस्ति नीलो घटः इति विशेषणविशेष्ययोः समानविभक्तिकत्वं समानाधिकरण्यं भवत्येव। तत् त्वम् इति तयोः द्वयोः अपि त्वमिति प्रकारं ब्रह्म तदिति प्रकारी ब्रह्म तत् त्वं तदित्यपि प्रथमैकवचनं रूपं त्वमित्यपि प्रथमैकवचनं रूपम् अहमित्यपि प्रथमैकवचनं रूपं ब्रह्म इत्यपि प्रथमैकवचनं रूपम् अहं ब्रह्मास्मीति। एतत् ब्रह्म इति ऐतदात्म्यमिदं ब्रह्म इदं जगत् जगत् ऐतदात्म्यम् एतत् जगत् समानाधिकरण्यं वर्तते। सामानाधिकरण्यं विशेषणविशेष्ययोः भवत्येव। नीलो घटः इत्यादिष्वपि भवति। तेन नीलशब्देन किमुच्यते? नैल्यविशिष्टः घटः एव उच्यते। त्वमित्यनेन किमुच्यते? प्रकारभूतजीवविशिष्टः परमपुरुषः एव उच्यते। जीवशरीरः परमपुरुषः तत् इति प्रकारी ब्रह्म परमपुरुषः साक्षात् प्रतिपादितः। घटः इत्यनेन कम्बुग्रीवादिमद्व्यक्तिः प्रोक्तः। नीलः इत्यनेन नीलरूपविशिष्टः कम्बुग्रीवादिमद्व्यक्तिविशेषः प्रोक्तः। विशेषणमेव उच्यते। सामानाधिकरण्यं वर्तते लोकेऽपि वर्तते। सामानाधिकरण्यप्रतिपादनेन विशेष्यस्य वैभवः एव विशेषणवाचकेन पदेन प्रतिपादितो भवति। अतः सामानाधिकरण्यादिभिः मुख्यवृत्तैः सर्वचेतनाचेतनप्रकारं ब्रह्मैव अभिधीयते। तत्त्वमसि इत्यत्र अयमात्मा ब्रह्म इत्यत्र अहं ब्रह्मास्मि इत्यत्र सामानाधिकरण्येन किमुच्यते? एकार्थप्रतिपादनं। नीलो घटः नीलपदेन यः उक्तः स एव घटपदेनापि उच्यते। नीलः इति चेत् नीलविशिष्टः कः? घटः कम्बुग्रीवादिमद्व्यक्तिः एव। नाम घटपदेन यस्य अभिधानं तस्यैव अभिधानं नीलपदेनापि। अहं पदेन यस्य अभिधानं तस्यैव अभिधानं ब्रह्मपदेनापि। तत्पदेन यस्य अभिधानं तस्यैव अभिधानं त्वंपदेनापि। तत् त्वं समानाधिकरण्यम् अहं ब्रह्म इति समानाधिकरण्यम्। एकेन पदेन प्रकारमुखेन प्रकारिणः अभिधानम् एकेन साक्षात् प्रकारिणः अभिधानम्। घटपदेन प्रकारिणः अभिधानं नीलपदेन नैल्यरूपगुणरूपप्रकारमुखेन प्रकारिणः घटस्यैव अभिधानं। नीलपदं केवलं नैल्यं तु न वक्ति नैल्यविशिष्टमेव वस्तु वक्ति। अहं पदमपि केवलं मां न वक्ति अपि तु मच्छरीरः परमपुरुषः यो वर्तते तमेव वक्ति। अहं ब्रह्म मच्छरीरः सः परमपुरुषः परं ब्रह्म। त्वच्छरीरः
त्वच्छरीरं तत् परं ब्रह्म इत्येव खलु भवति। प्रकारद्वयमुखेन एकार्थनिष्ठत्वं घटपदेन घटत्वविशिष्टः घटः उच्यते, नीलपदेन नैल्यविशिष्टः एव कम्बुग्रीवादिमद्व्यक्तिः घटः उच्यते। अतः पदद्वयेनापि एकस्यैव अभिधानम्, एकनिष्ठत्वम्, एकार्थनिष्ठत्वं तस्य च एतस्मिन् पक्षे मुख्यता। यदा च एवमुच्यते तर्हि द्वयोः अपि पदयोः मुख्यत्वमेव। तत् त्वम् असि इत्यस्ति, असि इति अभेदो अस्ति, तत् त्वम् इति द्वयोः अपि न भवति। अतः तत्पदस्य त्वम्पदस्य च भागत्यागलक्षणाकार्या। तत्पदं सर्वज्ञत्वावच्छिन्नं चैतन्यं वक्ति, त्वम्पदम् अज्ञत्वावच्छिन्नं चैतन्यं वक्ति। अज्ञत्वं सर्वज्ञत्वम् इति उभयमपि परित्यज्यते चेत् चैतन्यं चैतन्यम् इत्येवं रूपेण एकं भवति। इदं चैतन्यम् एतत् चैतन्यम् उभयमपि एकम् असि इत्येवं रूपेण घटते इति तयोः द्वयोः अपि पदयोः एकः भागः त्यक्तव्यः भवति। सर्वज्ञत्वम् अज्ञत्वम् इत्याकारकम् भागत्यागलक्षणा कल्पनीया भवति। अत्र तु लक्षणाकल्पनायाः आवश्यकता एव नास्ति, मुख्यवृत्तेनैव भवति। यत्र मुख्यवृत्तेनैव अन्वयो भवति तत्र लक्षणापरिकल्पना अन्याय्या भवति। अग्रे वक्ष्यति अपि पुनः। अस्तु, लक्षणाकल्पना कार्या चेदपि एकत्र लक्षणाकल्पनं भवतु, उभयत्र लक्षणाकल्पनं केन न्यायेन क्रियते तस्यापि अवकाशो नास्ति। यथा कथमपि चैतन्यैक्यप्रतिपादनार्थम् अन्वयः कारयितव्यः इति दृष्ट्या उभयत्र लक्षणापरिकल्पनमपि कृत्वा मुख्यवृत्तत्वमपि परित्यज्य अन्याय्यः एकः मार्गः भवद्भिः आश्रीयते। अतः तत् अस्मत्कृते न रोचते, अतः उपपादयन्ति तस्य च एतस्मिन् पक्षे मुख्यता अमुख्यता नास्ति। तथा हि तत्त्वमिति सामानाधिकरण्ये तदित्यनेन जगत्कारणं तत्त्वं तत् इत्यनेन किमुच्यते? जगत्कारणं सर्वकल्याणगुणाकरं निरवध्यं ब्रह्म उच्यते। त्वम् इत्यनेन त्वं कः? चेतनसमानाधिकरणवृत्तेन जीवः उच्यते। जीव अन्तर्यामी यः परमपुरुषः स्थितः सः उच्यते त्वं। जीवशरीरः परमात्मा। जीवः शरीरमेव खलु, यथा सम्पूर्णं जगदेव शरीरं तर्हि चेतनोऽपि जीवः अपि शरीरम्। अतः जीवान्तर्यामिरूपेण विद्यमानः त्वम् इत्यनेन उच्यते। अतः तच्छरीरं तदात्मतया अवस्थितं तत्प्रकारमेव ब्रह्म उच्यते। सम्पूर्णजगच्छरीरतया भवति चेत् जीवशरीरतयापि स एव वर्तते। अतः जीवशरीरः परमपुरुषः परं ब्रह्म, जीवशरीरं परं ब्रह्मैव त्वमित्यनेन उच्यते। अतः सामानाधिकरण्यमपि योग्यं भवति, मुख्यवृत्तमेव भवति, लक्षणाकल्पनीया न भवति। अतः यदि शरीरशरीरीभावरूपः अर्थः घटकश्रुत्याधारेण अङ्गीक्रियते तदविरोधेन अर्थानुसन्धानं कर्तव्यं। तदानीं तु अभेदश्रुतीनामपि अर्थवर्णनं सुलभेनैव मार्गेण भवति। महान् प्रयासः भागत्यागलक्षणादिकमपि अङ्गीकृत्य तस्य पदस्य अन्यान्य अर्थं सर्वज्ञत्वावच्छिन्नं चैतन्यम् अज्ञत्वावच्छिन्नं चैतन्यम् इत्येवं रूपेण अर्थपरिकल्पनं कृत्वा तत्र एकः भागः परित्यज्यते इत्यादि रूपेण उपपाद्य अर्थोपवर्णनादि महान् प्रयासः शिरोवेष्टनप्राणायामः न कार्यः। सर्वसुलभमार्गेण साक्षात् प्राणायामः भवितुमर्हति। साक्षात् सुलभरूपेण स्वाभाविकरूपेणैव विद्यमानस्य पदस्य तत्तदर्थानुसन्धानं क्रियते चेदपि तेनैव अर्थेन तयोः द्वयोः अपि अन्वयः सुलभमार्गेणैव चलति इति कृत्वा तत्तादृशः प्रयासः अन्याय्यः। अतः
तदात्मतया अवस्थितं तत्प्रकारं ब्रह्मैव त्वमिति पदेनापि उच्यते। अतः तत्पदमपि ब्रह्मवाचकं त्वं पदमपि ब्रह्मवाचकं तेन क्लेशो नास्ति। अन्वयोऽपि भवति, सामानाधिकरण्यमपि साधितं भवति। ततोपि विशेषतः परमपुरुषस्य वैभवप्रतिपादनं भवति। विशेषणं विशेष्यस्य वैभवप्रतिपादनार्थमेव खलु भवति। अत एव खलु तद्विशेषणं क्वालिटी इत्येवं रूपेण खलु आङ्ग्लभाषायाम् उच्यते। क्वालिटी विशेषणप्रतिपादनेन विशेष्यस्य वैभवः प्रदर्शितो भवति। अयं चेतनः लोके विद्यमानाः अचेतनाः सर्वोऽपि परमपुरुषस्य विशेषणभूताः प्रकारभूताः तदीयवैभवरूपेण विद्यमानाः। अतः विस्तृतोऽयं प्रपञ्चः परमपुरुषस्य वैभवमेव प्रतिपादयति। अत एव लोके चित्रविचित्ररूपेण विद्यमानं सृष्ट्यादिकमपि प्रकृतिरमणीयतादिकमपि आलोक्य वयम् अत्यन्तं सन्तोषमनुभवामः यत् परमपुरुषस्य विशेषणरूपेण प्रकाररूपेण विद्यमान सृष्टिमिमं पश्यन्तु, सर्जनमिदं पश्यन्तु इत्येवं रूपेण वदन्तः वयं तदीयं वैभवमेव आलोकयामः। अतः सः परमपुरुषः सम्पूर्णरूपेण वैभवपरिपूर्णः, सविशेषणः, साकारः, सगुणः, सर्वथा नायं निर्गुणः निराकारः इत्याकारकः अपि सर्वसम्मतः श्रुत्यनुगुणः सिद्धान्तः अपि अनेन संसाधितः भवति इति दृष्ट्या एतादृशम् अर्थानुसन्धानं कृत्वा अस्मत्कृते अभेदश्रुतीनाम् अर्थवर्णनप्रकारं दर्शयन्ति आचार्याः इत्यभिप्रायः। तदग्रे अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः।